सह निदेशकत्वेन घोषितः अस्मि। अहं यदारभ्य एतस्मिन् परिसरे पदार्पणम् अकरवं तदारभ्य प्राचार्याः ये आसन् अनन्तरं ये निदेशकाः अभवन् इदानीं मम सुहृद्वरः निदेशकः अस्ति। एतावत्पर्यन्तम् अहं सह निदेशकः एव अस्मि, निदेशकेन सह एव अस्मि। अतः सह निदेशकः अहम् इति आत्मना प्रख्यातः अपि अस्मि। यदापि अहं निदेशकपदाय टी.एम्. शास्त्रीवर्याः भवन्तु अथवा वर्केडिवर्याः भवन्तु बहुवारम् अहं निर्दिष्टः भवन्तः अमुकपरिसरे निदेशकत्वेन गन्तव्यं। तथा तेषां मानसपटले अहं बहूनां परिसराणां निदेशकः अस्मि, परन्तु मम मनसि निदेशकपदाय मतिः न अभवत्। अहं न गच्छामि, न वाञ्छामि इति तान् सूचितवान्। एतत् भवनद्वयं यदा अभवत् तदानीम् अहं कुलपतिवर्या अहमेव प्रथमम् उक्तवान्, श्रीमन् एतस्मिन् परिसरे भवनद्वयं जायमानमस्ति, तर्हि तस्मिन् भवने यदि निदेशकः उपविशति अस्मिन् भवने द्रष्टा न भविष्यति। अतः कश्चित् शैक्षिकगतिविधीं द्रष्टुं एकेडेमिक् डैरेक्टर् अथवा एकेडेमिक् प्रभारी इन्चार्ज् कश्चित् स्यात्, तदानीं कार्याणि सुमुखानि भविष्यन्ति। ते उक्तवन्तः अस्तु अस्तु इति। पुनः एकस्मिन् सन्दर्भे उक्तवन्तः भवतां परिसरे किमर्थम्, अन्येषु परिसरेषु अपि यथा केन्द्रीयविद्यालयेषु वैस् प्रिन्सिपल्स् भवन्ति तथैव परिसरेषु अपि वयं एकं सह निदेशकं निर्धारयामः। तदर्थं कमिटी काचित् रचिता, प्रतिपरिसरं त्रयः चेतव्याः इति निदेशकेन त्रयाणां नामानि प्रेषणीयानि।